आघाता अजाव्यः यत्पुरुषव्यधवः प्रतिभाव्यकल्पयन् उदन्तिमस्य गौदाहो आभूरोपादा उच्यते ब्राह्मणो स्वमुखमासीत् बाहुराजन्यः कृतः पूर्वोत्तरस्येत् वैश्यः तद्भागं श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्याः आसीदन्तरिक्षं श्रीकृष्णाभ्यौ समवर्तत तद्भ्यामो वर्तिशस्वात्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभ्योऽध्ययनास्ते माताभस्ताभ्यं राजहार चक्रः प्रविद्वान् प्रतिशतस्वः तमेवं विद्वान् अमृतयः भगते नान्यपन्थानयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः धर्माणि प्रमाण्यासन् तेषां महिमानसजन्ते पितृभूते साभ्यः सन्ति देवाः अभ्यः सम्भूतः प्रभिजेरसाच्च विश्वकर्मणस्य समवर्तताभि तस्य त्वष्टादिरुधद्भूपतेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृतयः भवति नान्यः पन्था विद्यते येनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां प्रविच्छन्ति भेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्म्यं जनयन्तः देवाग्रे तदब्रुवन् यस्यैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रीष्ठते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं यस्यां हिरण्यं इन्द्रेयं नामश्वं पुरुषानहम् अश्वपूर्वामृतमध्याम् अस्मिनाथप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मादेवी कुसुदां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं मध्ये स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे श्रीरां त्वां प्रणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽधविवः तस्य फलानि तपसानुदन्तमायान्तरायाश्च भाग्येन लक्ष्मीः उपैतमां देव सकः कीर्तिश्च सह प्रादुर्भूतस्य अक्षयस्मिन् कीर्तिमृत्तिं दधामहे तृप्तिरासानां येषालक्ष्मीर्नाशयाम्यहम् अभोजमसमर्थिं च सर्वान् निर्मलमे गृहात् गन्धद्वारानुराधयामि कवचाङ्गरीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः सामवागोदिं भाचः सत्यमशीमहे अशोनापूर्वपमन्नस्य मयुश्रीश्रयतां विशः कर्तमेन प्रजा भूतामयि सम्भवकर्तमः श्रियं भासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तस्मिन्ध्यानचिक्लेकवसमे गृहे विजदेवीं मातरं श्रियं भासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हे ममालिनीं सूर्यां हिरण्मयीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्योऽश्वान् मुण्डेयं पुरुषानहं यस्य चित्तयतो भूत्वा गृहादाद्यमन्वहौ श्रियः